श्री महाकाल शनि मृत्युंजय स्तोत्रम्। ॐ अस्य श्री महाकाल शनि मृत्युंजय स्तोत्रमन्त्रस्य पिप्पलादि ऋषिरनुष्टुप् छन्दो महाकाल शनिर्देवता सं बीजमायुषु शक्तिः कालपुरुषायेति कीलकम्। मम कालापमृत्युनिवारणार्थे पाठे विनियोगः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकालशनिः पुरारिर्जयत्यशेषासुरनाशकारी। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं। तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणमपमृत्युनिवारणं शनिमन्त्रप्रभेदाय तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं अनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवधुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरण मायुवृद्धिकरं नृणां। यद्भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्धि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन्मन्दं बाहुवो महाग्रहं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जाह्नवो तूडचरं न्यस्य पादयोस्तु शरैश्चरम्। एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः। कल्पादियुगभेदाश्च करङ्गन्यासस्वरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभवाद्याब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवौ सौरे च नमस्तेस्तु गण्डयोर्विन्यसेदृतून्। श्रावणं भावयेद्रक्षोण नमः कृष्णनिभाय च। महोग्राय नमो भार्दं तथा श्रवणयोर्न्यसेत्। नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे। नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत्। मार्गशीर्षे न्यसेद्बाहुर्महारौद्रस्य ते नमः। ऊर्ध्वलोकनिवासाय पौषं च हृदये न्यसेत्। नमः कालप्रबोधाय माघं वे चोदन्यसेत्। मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा। ऊर्वो न्यसेत् चैत्रमासं नमः शिवोद्भवाय च। वैशाखं विन्यसेज्जाह्नोर्नमः संवर्तकाय च। जङ्घयोर्भावयेर्ज्येष्ठं भैरवाय नमस्तथा। आषाढं पाद्योश्चैव शनैः च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपादमस्तके। न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च। नयसेन्मूलं पादयोश्च ग्रहाय शनैः नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत्। न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च। विष्णुभं भावे जङ्घु भयशिष्टतमायते। जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः। उरुद्वये वारणो न्यसेत् कालभृते नमः। पूर्वभाद्रं न्यसेद्मेढ्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च न्यसेद्नाभौ नमो मन्दचराय च। गर्भदेशे न्यसेद्दस्त्रं नमः श्यामतराय च। नमो भोगस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्। न्यसेत्कृत्तिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावे धस्ते नमस्ते खड्गधारिणे। मृगं न्यसेत्तद्वाम हस्ते त्रिदण्डुलसिताय च। दक्षोर्धभावे दौद्रं नमो वै बाणधारिणे। पुनर्वसुर्मूर्धे नमो वै चापधारिणे। तिष्यं न्यसेद्दक्षबाहु नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहु चोग्रचापाय ते नमः। मघं विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगर्षच्च नमः क्रूरग्रहाय च। भावयेद् दक्षनासाया मर्यमाण्यस्य योगिने। भावयेद्वामनासायां हस्तर्क्षं धारणे नमः। त्वष्ट्रारं न्यसेद्दक्षकर्णे कृशरान्नप्रियाय ते। स्वातिं न्यसेद्वामकर्णे नमो भृम्नमयाय ते। विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये। मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनाय ते। साक्रं न्यसेच्च शिरसि नमः संवर्तकाय च। विषकुम्भ भवेयच्छ शीर्षसन्धौ कलायते। प्रीतियोगं भ्रुवो सन्धौ महामन्दं नमोऽस्तु ते। नेत्रयोः सन्धवायुष्मा द्योग्यं भीष्माय ते नमः। सौभाग्यं भावे नासा सन्धौ फलासनाय च। शोभनं भावेत्कर्णे सन्धौ पुण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत्। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। धृतिं न्यसे दक्षबाहु पृष्ठे छायासुताय च। तन्मूलसन्धौ शूलं च न्यसेदुग्राय ते नमः। तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तदुङ्गुली मूलसन्धौ कृष्णाय ते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः। तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांस दक्षपार्श्व सन्धौ कालात्मने नमः। परिघं भावेद्वाम पार्श्वसन्धौ नमोऽस्तु ते। न्यसेदक्षोरुसन्धौ च शिवं वै कालसाक्षिणे। तज्जानो भावे सिद्धिं महादेहाय ते नमः। साध्यं न्यसेच्च तद्गुल्फौ सन्धौ घोराय ते नमः। न्यसेत्तदङ्गुलीयसन्धौ शुभ्रं रौद्राय ते नमः। न्यसेद्वामारुसन्धौ च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत् सद्योगिने नमः। ऐन्द्रं तद्गुल्फसन्धौ च। योगाधीशाय ते नमः। न्यसे तदङ्गुलिसन्धौ नमो भव्याय वैधृतिं चर्मणि बवकर्णं भावयेद्यज्वने नमः। बालवं भावे दत्रे संहारक नमोऽस्तु ते। कौलवं भावे दस्नि नमस्ते सर्वभक्षिणे। तैतिलं भावे नमसे आममांसप्रियाय ते। गरं न्यसेत्वपायां च सर्वग्रासाय ते नमः। न्यसेद्वणिजं मञ्जायां सर्वान्तक नमोऽस्तु ते। विपरे विभाये द्विष्टिं नमो मन्युग्रतेजसे। रुद्रमित्रपितृवसु वारिणीताश पञ्च च मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्ताय खेचराय स्वरूपिणे। पुरुहूत सदमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्नि नक्तचराश्चैव वरुणायमयोनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये। वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुध्यपूषा पश्दस्त्राश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे। राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत्। ऊर्ध्वं हस्तदक्षनखस्वेत्यकलाय ते नमः। तुलुश्चस्थाय सौम्याय नक्रकुम्भगृहाय च। समीरत्वष्टजीवाश्च विष्णुतिग्मद्युतिन्नशेत्। ऊर्ध्वं वामहस्त नखेष्वन्यग्रहनिवारिणे। तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद्भीमदशे नमः। सोमवारं न्यसेदास्ये नमो मृतिप्रियाय च। भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेध्रे न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मल्लद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाम्य शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतु नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वानाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं। मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानां भयङ्करं। मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं। मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानामघकारिणां। मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदां शान्तमव्ययं। मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भवाभावस्वरूपिणं। मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकाल मृत्युहरणमपमृत्युनिवारणं। मृत्युञ्जयं महाकालं। नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दुर्निक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालस्य वशगा सर्वे न कालः कस्यचिद् वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरं। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चण्डीषु रुद्रडाकन्या क्रान्तचण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुक्रसंयुक्तो जिह्वायां ललितः पुनः शतजस्तामसी शोभे स्थिरात्मा विद्युतायुतः। नमोऽनन्तो मुनिरित्येष शनितुष्टिकरः शिवे। आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं नैव सद्वर्षावधिप्रिये। ज्वरा सर्वे विनश्यन्ति दद्रु विस्फोटकाच्छुकाः। देवासौरिं स्मरेद्रात्रौ महाकालं यजन् पठेत्। जन्मक्षेत यदा सौरिर्जपेदेत् सहस्रकं वेधके वामवेधे वा जपेत् अर्धसहस्रकं। द्वितीये द्वादशे मन्दे तनो वा चाष्टमेऽपि वा तत्तादृशौ भवेद्यावत् पठेत्तावधिदिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ सद्युग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे अस्थमूले तैलकुम्भाग्रतो गृहे नियमेनाकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं। परं स्वस्थयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं। प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं। नाग्रितो न जलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदि हितं कथनीयं महादेवे नैवा भक्तस्य कस्यचित्। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्काशं काशपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्घतुषाराभं शिरुर्दारणवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं। सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं। ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकालशनिः पुरारिर्जयत्यशेषासुरनाशकारी। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं। तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणमपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं अनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवधुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरण मायुवृद्धिकरं नृणां। यद्भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्धि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन्मन्दं बाहुवो महाग्रहं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जाह्नवो तूडचरं न्यस्य पादयोस्तु शनैश्चरम्। एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शनै न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः। कल्पादियुगभेदाश्च करङ्गन्यासस्वरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभवाद्याब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसे दयने भ्रुवौ सौरे च नमस्तेस्तु गण्डयोर्विन्यसेदृतून्। श्रावणं भावयेद्रक्षोण नमः कृष्णनिभाय च। महोग्राय नमो भार्दं तथा श्रवणयोर्नसेत्। नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे। नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत्। मार्गशीर्षे न्यसेद्बाहुर्महारौद्रस्य ते नमः। ऊर्ध्वलोकनिवासाय। पौषं तु हृदये न्यसेत्। नमः कालप्रबोधाय माघं वै चोदन्यसेत्। मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा। ऊर्वो न्यसेत् चैत्रमासं नमः शिवोद्भवाय च। वैशाखं विन्यसेज्जाह्नुर्नमः संवर्तकाय च। जङ्घयोर्भावैर्ज्येष्ठं भैरवाय नमस्तथा। आषाढं पाद्योश्चैव शनैः च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपादमस्तके। न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च। न्यसेन्मूलं पादयोश्च ग्रहाय शनैः नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत्। न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च। विष्णुभं भावे जङ्घु भयशिष्टतमायते। जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः। उरुद्वये वारणो न्यसेत् कालभृते नमः। पूर्वभाद्रं न्यसेद्मेढ्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च न्यसेद्नाभौ नमो मन्दचराय च। गर्भदेशे न्यसेदस्त्रं नमः श्यामतराय च। नमो भोगस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्। न्यसेत्कृत्तिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावेद्धस्ते नमस्ते खड्गधारिणे। मृगं न्यसेत्तद्वाम हस्ते त्रिदण्डुलसिताय च। दक्षोर्ध्वभावेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसुर्मूर्धे नमो वै चापधारिणे। तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहौ चोग्रचापाय ते नमः। मघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगश्च नमः क्रूरग्रहाय च। भावयेद् दक्षनासाया मर्यमाण्यस्य योगिने। भावयेद्वामनासायां हस्तर्क्षं धारणे नमः। त्वष्ट्रारं न्यसेद्दक्षकर्णे कृशरान्नप्रियायते। स्वातिं न्यसेद्वामकर्णे नमो बृंहणमयायते। विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये। मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनायते। साक्रं न्यसेच्च शिरसि नमः संवर्तकाय च। विषकुम्भ भवेयच्छ शीर्षसन्धौ कलायते। प्रीतियोगं भ्रुवो सन्धौ महामन्दं नमोऽस्तु ते। नेत्रयोः सन्धवायुष्मद्योग्यं भीष्माय ते नमः। सौभाग्यं भावे नासा सन्धौ फलासनाय च। शोभनं भावेत्कर्णे सन्धौ पुण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत्। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। धृतिं न्यसे दक्षबाहौ पृष्ठे छायासुताय च। तन्मूलसन्धौ शूलं च न्यसेदुग्राय ते नमः। तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तदुङ्गुलीमूलसन्धौ कृष्णाय ते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः। तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत् कालाग्नये नमः। व्यतिपातं कराग्रेषु न्यसेत् कालकृते नमः। वरीयांस दक्षपार्श्व सन्धौ कालात्मने नमः। परिघं भावेद्वाम पार्श्वसन्धौ नमोऽस्तु ते। न्यसेदक्षोरुसन्धौ च। शिवं वै कालसाक्षिणे तज्जानुभावे सिद्धिं महादेहाय ते नमः। साध्यं नशेच्च तद्गुल्फौ सन्धौ घोराय ते नमः। नसेत्तदङ्गुलीयसन्धौ शुभ्रं रौद्राय ते नमः। नसेद्वामारुसन्धौ च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानु न्यसेत् सद्योगिने नमः। ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः। नसेत्तदङ्गुलीसन्धौ नमो भव्याय वैधृतिं चर्मणि बवकर्णं भावयेद्यज्वने नमः। बालवं भावे दत्रे संहारक नमोऽस्तु ते। कौलवं भावे दस्नि नमस्ते सर्वभक्षिणे। तैतिलं भावेन्मसे आममांसप्रियाय ते। गरं नसेत्वपायां च सर्वग्रासाय ते नमः। नसेद्वणिजं मञ्जायां सर्वान्तक नमोऽस्तु ते। विपरे विभाये दृष्टिं नमो मन्युग्रतेजसे। रुद्रमित्रपितृवसु वारिणीताश पञ्च च मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्ताय खेचराय स्वरूपिणे पुरुहूत सदमखे विश्ववेधो विधुस्तथा मुहूर्ताश्च वामपाद नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्नि नक्तचराश्चैव वरुणायमयोनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुध्यपूषा पश्दस्त्राश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रेश्च विभावयेत्। ऊर्ध्वं हस्तदक्षनखस्वेत्यकलाय ते नमः। तुलुश्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजीवाश्च विष्णुतिग्मद्युतिन्नशेत्। ऊर्ध्वं वामहस्त नखेष्वनग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च नसेद्भीमदशे नमः। सोमवारं नसेदास्ये नमो मृतिप्रियाय च। भौमवारं नसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेध्रे न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मल्लद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाम्य शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतु नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वानाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सुखदुःखानां भवाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकाल मृत्युहरणमपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगा सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चण्डीषु रुद्रडाकन्या क्रान्तचण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुक्रसंयुक्तो जिह्वायां ललितः पुनः शतजस्तामसी शोभे स्थिरात्मा विद्युतायुतः। नमोऽनन्तो मुनिरित्येष शनितुष्टिकरः शिवे। आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं नैव सद्वर्षावधिप्रिये। ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकाच्छुकाः। देवासौरिं स्मरेद्रात्रौ महाकालं यजन् पठेत्। जन्मक्षेत यदा सौरिर्जपेदेत् सहस्रकं वेधके वामवेधे वा जपेत् अर्धसहस्रकं। द्वितीये द्वादशे मन्दे तनो वा चाष्टमेऽपि वा तत्तादृशौ भवेद्यावत् पठेत्तावधिदिनावधि। चतुर्थे दशमे वापि सप्तमे नव पञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ सद्युग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे अस्थमूले तैलकुम्भाग्रतो गृहे नियमेनाकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं। परं स्वस्थयनं पुण्यं स्तोत्रं मृत्युञ्जयाविधं कालक्रमेण कथितं न्यासक्रमसमन्वितं। प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं। नाग्रितो न जलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदि हितं कथनीयं महादेवे नैवा भक्तस्य कस्यचित्। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्काशं काशपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं शिरुर्दारणवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं। विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं। ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकालशनिः पुरारिर्जयत्यशेषासुरनाशकारी। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितम्। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं। तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनैर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणमपि मृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं अनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवधुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरण मायुवृद्धिकरं नृणां। यद्भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्धि विन्यस्य मुखे वैवस्वतं न्यसेत्। गले तु विन्यसेन्मन्दं बाहुवो महाग्रहं न्यसेत्। हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत्। जाह्नवो तूडचरं न्यस्य पादयोस्तु शनैश्चरम्। एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शनै न्यासं ध्यानं प्रवक्ष्यामि तनौ शार्वा पठेन्नरः। कल्पादियुगभेदाश्च करङ्गन्यासस्वरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभवाद्याब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवौ। सौरे च नमस्तेस्तु गण्डयोर्विन्यसेदृतून्। श्रावणं भावयेद्रक्षोण नमः कृष्णनिभाय च। महोग्राय नमो भार्दं तथा श्रवणयोर्नसेत्। नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे। नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत्। मार्गशीर्षे न्यसेद्बाहुर्महारौद्रस्य ते नमः। ऊर्ध्वलोकनिवासाय पौषं च हृदये न्यसेत्। नमः कालप्रबोधाय माघं वे चोदन्यसेत्। मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा। ऊर्वो न्यसेत् चैत्रमासं नमः शिवोद्भवाय च। वैशाखं विन्यसेज्जान्वुर्नमः संवर्तकाय च। जङ्घयोर्भावैर्ज्येष्ठं भैरवाय नमस्तथा। आषाढं पाद्योश्चैव शनैः च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपादमस्तके। न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च। नयसेन्मूलं पादयोश्च ग्रहाय शनैः नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत्। न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च। विष्णुभं भावे जङ्घु भयशिष्टतमाय ते। जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः। उरुद्वये वारणो न्यसेत् कालभृते नमः। पूर्वभाद्रं न्यसेद्मेढ्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च न्यसेद्नाभौ नमो मन्दचराय च। गर्भदेशे न्यसेदस्त्रं नमः श्यामतराय च। नमो भोगस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्। न्यसेत्कृत्तिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावेधस्ते नमस्ते खड्गधारिणे। मृगं न्यसेत्तद्वाम हस्ते त्रिदण्डुलसिताय च। दक्षोर्धभावेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसुर्मूर्धे नमो वै चापधारिणे। तिष्यं न्यसेद्दक्षबाहु नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहु चोग्रचापाय ते नमः। मघं विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगश्च नमः क्रूरग्रहाय च। भावयेद् दक्षनासाया मर्यमाण्यस्य योगिने। भावेद्वामनासायां हस्तर्क्षं धारणे नमः। त्वष्ट्रारं न्यसेदक्षकर्णे कृशरान्नप्रियाय ते। स्वातिं न्यसेद्वामकर्णे नमो भृम्नमयाय ते। विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये। मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनाय ते। साक्रं न्यसेच्च शिरसि नमः संवर्तकाय च। विषकुम्भ भवेयच्छ शीर्षसन्धौ कलाय ते। प्रीतियोगं भ्रुवो सन्धौ महामन्दं नमोऽस्तु ते। नेत्रयोः सान्धवायुष्म द्योग्यं भीष्माय ते नमः। सौभाग्यं भावे नासा सन्धौ फलासनाय च। शोभनं भावेत्कर्णे सन्धौ पुण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धौ विभावयेत्। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। धृतिं न्यसेदक्षबाहु पृष्ठे छायासुताय च। तन्मूलसन्धौ शूलं च न्यसेदुग्राय ते नमः। तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तदुङ्गुलीमूलसन्धौ कृष्णाय ते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणान्तन्मूलसन्धौ भूतसन्तापिने नमः। तत्कूर्परे नसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांस दक्षपार्श्व सन्धौ कालात्मने नमः। परिघं भावेद्वाम पार्श्वसन्धौ नमोऽस्तु ते। नसेदक्षोरुसन्धौ च शिवं वै कालसाक्षिणे। तज्जानो भावे सिद्धिं महादेहाय ते नमः। साध्यं नसेच्च तद्गुल्फौ सन्धौ घोराय ते नमः। नसेत्तदङ्गुलीयसन्धौ शुभ्रं रौद्राय ते नमः। नसेद्वामारुसन्धौ च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत् सद्योगिने नमः। ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः। नसेत्तदङ्गुलीसन्धौ नमो भव्याय वैधृतिं। चर्मणि बवकर्णं भावयेद्यज्वने नमः। बालवं भावे दत्रे संहारक नमोऽस्तु ते। कौलवं भावे दस्नि नमस्ते सर्वभक्षिणे। तैतिलं भावेन्मसे आममांसप्रियाय ते। गरं नसेत्वपायां च सर्वग्रासाय ते नमः। नसेद्वणिजं मञ्जायां सर्वान्तक नमोऽस्तु ते। विपरे विभाये द्विष्टिं नमो मन्युग्रतेजसे। रुद्रमित्रपितृवसु वारिणीताश पञ्च च। मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्ताय खेचराय स्वरूपिणे। पुरुहूतसदमखे विश्ववेधो विधुस्तथा। मुहूर्ताश्च वामपाद नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्नि नक्तचराश्चैव वरुणायमयोनकान्। मुहूर्ताश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये। वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुध्यपूषा पश्दस्त्राश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे। राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत्। ऊर्ध्वं हस्तदक्षनखस्वेत्यकलाय ते नमः। तुलोश्चस्थाय सौम्याय नक्रकुम्भगृहाय च। समीरत्वष्टजीवाश्च विष्णुतिग्मद्युतिन्नशेत्। ऊर्ध्वं वामहस्त नखेष्वन्यग्रहनिवारिणे। तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च नसेद्भीमदशे नमः। सोमवारं नसेदास्ये नमो मृतप्रियाय च। भौमवारं नसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेध्रे न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मल्लद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाम्य शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतु नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वानाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदां शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भवाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणमपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दुर्नीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालस्य वशगा सर्वे न कालः कस्यचिद् वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरं। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चण्डीषु रुद्रडाकन्या क्रान्तचण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुक्रसंयुक्तो जिह्वायां ललितः पुनः शतजस्तामसी शोभे स्थिरात्मा विद्युतायुतः। नमोऽनन्तो मुनिरित्येष शनितुष्टिकरः शिवे। आद्यान्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं नैव सद्वर्षावधिप्रिये। ज्वरा सर्वे विनश्यन्ति दद्रु विस्फोटकाच्छुकाः। देवासौरिं स्मरेद्रात्रौ महाकालं यजन् पठेत्। जन्मक्षेत यदा सौरिर्जपेदेत् सहस्रकं वेधके वामवेधे वा जपेत् अर्धसहस्रकं। द्वितीये द्वादशे मन्दे तनो वा चाष्टमेऽपि वा तत्तादृशौ भवेद्यावत् पठेत्तावधिदिनावधि। चतुर्थे दशमे वापि सप्तमे नव पञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ सद्युग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे अस्थमूले तैलकुम्भाग्रतो गृहे नियमेनाकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं। परं स्वस्थयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमं समन्वितं। प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं। नाग्रितो न जलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदि छेदात्मनो हितं। कथनीयं महादेवे नैवा भक्तस्य कस्यचित्। श्रीनवग्रह स्तोत्रम्। जपाकुसुम सङ्काशं काशपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं शिरुर्दारणवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं। ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः।